नमस्ते समृद्धि वार्ता श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी अखिल भारतीय वैद्यकीय प्रवेश परीक्षायां कैरल्यां DB दीप्निया प्रथमस्थानम् अलङ्कृता अस्ति। अखिल भारतीय तले 20,107 अङ्केषु सा 34,600 अङ्कानि सम्पाद्य 9,100 स्थानं सम्पादितवती। स्वयं बालिका कोळिकोड जिल्लायां पेराम्ब्र आवळ स्वदेशिनी अस्ति। इस्राയേൽ ഇറാൻ രാഷ്ട്രയോः परस्पर आक्रमण प्रत्याक्रमण पश्चात्तले पश्चिमेष्या अत्यन्तं प्रक्षुब्धा भवति। इरान् राष्ट्रं प्रतिरुध्य आगामिनि दिनेषु आक्रमणे सज्जं भवतीति इस्राയേൽ राष्ट्रम्। US, फ्रान्स्, ब्रिटन् राष्ट्राणि इस्राയേൽ राष्ट्रस्य साहाय्यम् आचरन्ति चेत् पश्चिमेष्यायां स्थितानां तेषां सैनिक आस्थानानि आक्रमेत् इति इरान् राष्ट्रं पूर्वसूचनाम् अदात्। इस्राയേൽ सैनिक आक्रमणे इरान् सैन्यस्य 2 सैनिकनेतारौ मृतौ आस्ताम्। एकदिनस्य अन्तरे इरान् राष्ट्रस्य 50,100 लक्ष्यस्थानेषु आक्रमणं कृतवान् इति इस्राയേൽ सैनिकनेतृत्वम् अवकाशवादम् उन्नयति स्म। धन्यवादः।